संस्कृत चित्रपदानी एक आसन्दः आसन्दः स्यूतः स्यूतः पत्रभारः पत्रभारः समीकरः समीकरः भ्रमणभासः भ्रमणभासः पर्वतः पर्वतः पर्यङ्कः पर्यङ्कः कटः दण्डदीपः दण्डदीपः चषकः चषकः कुन्दकः कुन्दकः अति सुंदर चित्रपदानि द्वितीय नौका नौका समार्जनी समार्जनी समार रंध्रिका रंध्रिका मापिका मापिका योजिनी योजिनी पत्रपेटिका पत्रपेटिका का अग्निपेटिका अग्निपेटिका निश्रेणी निश्रेणी सूचिका सूचिका छपमाला छपमाला तुला तुला अति सुंदरः चित्रपदानि त्रीणि युतकम् युतकम् उपनेत्रम् उपनेत्रम् कंकतम् कंकतम् अर्गलम् अर्गलम् पर्णम् पर्णम् व्यजनम् व्यजनम् आम्रफलम् आम्रफलम् गृहम् गृहम् संगणकम् संगणकम् द्वारम् द्वारम् फेनकम् फेनकम् वातयानम् वातयानम् अति सुंदरः